कोटि कोटि सहस्रैस्तु प्रधानां दन्तिनां तथा भयानां च भृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुः संयुगे देव्यां खड्गैः परशुकट्टिशैः केचिच्च चिक्षितुः शक्ति केचित् पाशांस्तभापरे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी तदस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैरप्रचिच्छेद निजशस्त्रास्त्रवर्षिणी आलयस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चण्डिका सोऽपि क्रुद्धोद्धूतसडो देव्या वाहनकेसरीं चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान् भुभुजे यांश्च युध्यमाना रणेऽम्बिका तत एव सद्यः सम्भूता गणाश्शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिकालासिकट्टिशैः नाशयन्तो सुरगणा देवी शत्रुकगृह्णिता अवादयन्तपटभानगणाः शङ्खांस्तथापरे मृदङ्गाश्च तथैवान्ये तस्मिन् Shiva